नमः संस्कृताय। संस्कृत व्याकरण के अतिथियों, मैं संस्कृताश्रिता सूरज भान प्रयागराज से आज हम इस वीडियो में संस्कृत संख्या ज्ञान का अध्ययन करेंगे। मित्रों, चैनल को सब्सक्राइब करें, लाइक करें, वीडियो को शेयर करना ना भूलें। एकः एकम एका, एकः एकम एका, द्वौ द्वे द्वे, द्वौ द्वे द्वे, त्रयः त्रीणि त्रिंशः, त्रयः त्रीणि त्रिंशः, चत्वारः चत्वारि चतस्रः, चत्वारः चत्वारि चतस्रः, पञ्च पञ्च, षट् षट्, सप्त सप्त, अष्ट अष्टौ, अष्ट अष्टौ, नव नव, दश दश, एकादश एकादश, द्वादश द्वादश, त्रयोदश त्रयोदश, चतुर्दश चतुर्दश, पंचदश पंचदश, षोडश षोडश, सप्तदश सप्तदश, अष्टादश अष्टादश, नवदश नवदश, एकोनविंशति एकोनविंशति, ऊनविंशतिः ऊनविंशतिः, एकान्नविंशतिः एकान्नविंशतिः, विंशतिः विंशतिः, एकविंशतिः एकविंशतिः, द्वाविंशतिः द्वाविंशतिः, त्रयोविंशतिः त्रयोविंशतिः, चतुर्विंशतिः चतुर्विंशतिः, पंचविंशतिः पञ्चविंशतिः, षड्विंशतिः षड्विंशतिः, सप्तविंशतिः सप्तविंशतिः, अष्टाविंशतिः अष्टाविंशतिः, नवविंशतिः नवविंशतिः, एकोनत्रिंशत् एकोनत्रिंशत्, ऊनत्रिंशत् ऊनत्रिंशत्, एकान्नत्रिंशत् त्रिंशत् एकान्नत्रिंशत्, त्रिंशत्, एकत्रिंशत् एकत्रिंशत्, द्वात्रिंशत् द्वात्रिंशत्, त्रयत्रिंशत् त्रयत्रिंशत्, चतुर्त्रिंशत् चतुर्त्रिंशत्, पंचत्रिंशत् पञ्चत्रिंशत्, षट्त्रिंशत् षट्त्रिंशत्, सप्तत्रिंशत् सप्तत्रिंशत्, अष्टात्रिंशत् अष्टात्रिंशत्, नवत्रिंशत् नवत्रिंशत्, एकोनचत्वारिंशत् एकोनचत्वारिंशत्, ऊनचत्वारिंशत् ऊनचत्वारिंशत्, एकान्नचत्वारिंशत् एकान्नचत्वारिंशत्, चत्वारिंशत् चत्वारिंशत्, एकचत्वारिंशत् एकचत्वारिंशत्, द्विचत्वारिंशत् द्विचत्वारिंशत्, द्वाचत्वारिंशत् द्वाचत्वारिंशत्, त्रिचत्वारिंशत् त्रिचत्वारिंशत्, त्रयचत्वारिंशत् त्रयचत्वारिंशत्, चतुर्चत्वारिंशत् चतुर्चत्वारिंशत्, पञ्चचत्वारिंशत् पञ्चचत्वारिंशत्, षट्चत्वारिंशत् षट्चत्वारिंशत्, सप्तचत्वारिंशत् सप्तचत्वारिंशत्, अष्टचत्वारिंशत् अष्टचत्वारिंशत्, अष्टाचत्वारिंशत् अष्टाचत्वारिंशत्, नवचत्वारिंशत् नवचत्वारिंशत्, एकोनपञ्चाशत् एकोनपञ्चाशत्, ऊनपञ्चाशत् ऊनपञ्चाशत्, एकान्नपञ्चाशत् एकान्नपञ्चाशत्, पञ्चाशत् पञ्चाशत्, एकपञ्चाशत् एकपञ्चाशत्, द्विपञ्चाशत् द्विपञ्चाशत्, द्वापञ्चाशत् द्वापञ्चाशत्, त्रिपञ्चाशत् त्रिपञ्चाशत्, त्रयःपञ्चाशत् त्रयःपञ्चाशत्, चतुःपञ्चाशत् चतुःपञ्चाशत्, पञ्चपञ्चाशत् पञ्चपञ्चाशत्, षट्पञ्चाशत् षट्पञ्चाशत्, सप्तपञ्चाशत् सप्तपञ्चाशत्, अष्टपञ्चाशत् अष्टपञ्चाशत्, अष्टपञ्चाशत् अष्टपञ्चाशत्, नवपञ्चाशत् नवपञ्चाशत्, एकोनषष्टिः एकोनषष्टिः, ऊनषष्टिः ऊनषष्टिः, एकानषष्टिः एकानषष्टिः, षष्टिः षष्टिः, एकषष्टिः एकषष्टिः, द्विषष्टिः द्विषष्टिः, द्वाषष्टिः द्वाषष्टिः, त्रिषष्टिः त्रिषष्टिः, त्रयषष्टिः त्रयषष्टिः, चतुःषष्टिः चतुर्षष्टिः, पञ्चषष्टिः पञ्चषष्टिः, षट्षष्टिः षट्षष्टिः, सप्तषष्टिः सप्तषष्टिः, अष्टषष्टिः अष्टषष्टिः, अष्टाषष्टिः अष्टाषष्टिः, नवषष्टिः नवषष्टिः, एकोनसप्ततिः एकोनसप्ततिः, ऊनसप्ततिः ऊनसप्ततिः, एकानसप्ततिः एकानसप्ततिः, सप्ततिः सप्ततिः, एकसप्ततिः एकसप्ततिः, द्विसप्ततिः द्विसप्ततिः, द्वासप्ततिः द्वासप्ततिः, त्रिसप्ततिः त्रिसप्ततिः, त्रयःसप्ततिः त्रयःसप्ततिः, चतुःसप्ततिः चतुःसप्ततिः, पञ्चसप्ततिः पञ्चसप्ततिः, षट्सप्ततिः षट्सप्ततिः, सप्तसप्ततिः सप्तसप्ततिः,
सप्तसप्तति सप्तसप्तति अष्टसप्तति अष्टसप्तति अष्टासप्तति अष्टासप्तति नवसप्ततिः नवसप्ततिः एकोनाशीति एकोनाशीति ऊनाशीति ऊनाशीति एकानाशीति एकानाशीति अशीति अशीति एकाशीति एकाशीति द्व्यशीति द्वयशीति त्रयशीति त्रयशीति चतुर्शीति चतुर्शीति पंचाशीति पंचाशीति षट्शीति षड्शीति सप्ताशीति सप्ताशीति अष्टाशीति अष्टाशीति नवाशीति नवाशीति एकोनवति एकोनवति उन्नवतिः उन्नवतिः एकान्नवतिः एकान्नवति नवतिः नवतिः एकनवतिः एकनवतिः द्विनवतिः द्विनवतिः द्वानवतिः द्वानवतिः त्रिनवतिः त्रिनवतिः त्रयोनवतिः त्रयोनवतिः चतुर्नवतिः चतुर्नवतिः पंचनवतिः पंचनवतिः षण्णवतिः षड्नवतिः षण्णवति नहीं होता इसीलिए आपको मैं षण्णवति। फंसा रहा था। षण्णवति षड्वति षण्णवति नहीं बनता है, इसीलिए हमने आपको झोंका कि आप पकड़ेंगे कि नहीं पकड़ेंगे। तो 96 बहुत पूछता है परीक्षा में, हर परीक्षा में आता है षण्वति षड्वतिः षण्वति षड्वतिः षण्वति षड्वतिः षण्वति षड्वतिः सप्तनवति सप्तनवति अष्टनवतिः अष्टनवति अष्टानवतिः अष्टानवतिः नवनवतिः नवनवतिः एकोनशतम् एकोनशतं शतम् शतं 1000 सहस्रम् 1000 सहस्रम् 10,000 अयुतम् 10,000 अयुतम् 1,00,000 लक्षम् 1,00,000 लक्षम् 10,00,000 न्यूतम प्रयुतम 10,00,000 न्यूतम प्रयुतम 1 करोड़ कोटिः 1 करोड़ कोटिः 10 करोड़ 10 कोटिः 10 करोड़ 10 कोटिः 1 अरब अर्बुदम 1 अरब अर्बुदम 10 अरब 10 अर्बुदम 10 अरब 10 अर्बुदम 10 अर्बुदम 10 अर्बुदम 10 अर्बुदम 1 खरब खरवम 1 खरब खरवम 10 खरब 10 खरवम 10 खरब 10 खरवम 1 नील नीलम 1 नील नीलम 10 नील 10 नीलम 10 नील 10 नीलम 1 पाद्म 1 पाद्म पद्मम 1 पद्म पद्मम 1 पद्म पद्मम 1 पद्म पद्मम 10 पद्म 10 पद्मम 10 पद्मम 10 पद्मम 1 शंख शंखम 1 शंख शंखम 10 शंख 10 शंखम 10 शंख 10 शंखम महाशंख महाशंखम। महाशंख महाशंखम। इस तरह से हमारा आज इस वीडियो में संस्कृत संख्या ज्ञान का अध्ययन हो चुका। इस वीडियो में इतना ही। तब तक के लिए नमः संस्कृताय। फिर मैं अगले वीडियो में पुनः आपसे मिलूंगा। तब तक के लिए नमः संस्कृताय।